श्री गुरुभ्यो नमः। अधिगच्छति शास्त्रार्थः स्मरति श्रद्धधाति च यत्कृपालेशतस्तस्मै नमोस्तु गुरवे सदा। स्वमात्रयानन्दयदत्र जन्तून् सर्वात्मभावेन तथा परत्र यच्छङ्करानन्दपदं हृदब्जे विभ्राजते तद्यतयो विशन्ति। ह्यः अस्माभिः किं चिन्तितम् इति किञ्चिदिव अवलोक्य अग्रिमं विचारं प्रति गच्छामः। तत्र अध्यासो मिथ्या इति पूर्वपक्षिणा उक्तं, तदीयः अभिप्रायः अस्माभिः ज्ञातः। मिथ्याशब्दः अपह्नववचनः एव तस्य मनसि वर्तते, तथा च अध्यासस्य अपलापं कर्तुम् इच्छति, न तु अध्यासस्य अनिर्वचनीयत्वं बोधयितुम् इच्छति पूर्वपक्षी। अध्यासस्य अपलापे कर्तव्ये हेतुत्वेन उपन्यस्यते सामग्र्यभावः इति। अध्यासः कुतः न सम्भवति? अध्यासस्य सामग्री नास्ति इति कृत्वा। का सा सामग्री? गुणकृतम् अवयवकृतं वा सादृश्यं सामग्री। इदं रजतम् इत्यत्र गुणकृतं सादृश्यं वर्तते, अयं सर्पः इति भ्रमस्थले अवयवकृतं सादृश्यं वर्तते, आत्मानात्मनोस्तु सादृश्यं नास्त्येव, आत्मनः निर्गुणत्वात् निरवयवत्वाच्च। तस्मात् अध्याससामग्री नास्ति इति कृत्वा तयोरध्यासः न सम्भवति इत्युक्ते तत्रोच्यते सादृश्यं विनापि अध्यासो दृश्यते, यथा लोहितस्फटिकः इत्यत्र। तदानीं सः पूर्वपक्षी वदति, भोः सः सोपाधिकभ्रमः। सोपाधिकभ्रमजननार्थं सादृश्यं नापेक्षितं, किन्तु सादृश्यस्य निरुपाधिकभ्रमं प्रति कारणत्वं मया स्वीक्रियते इत्युक्ते अस्मिन्नपि नियमे व्यभिचारः प्रदर्शयितुं शक्यते। पीतशङ्खः इति एकः निरुपाधिकभ्रमः वर्तते, अत्र च सादृश्यं विनैव एतादृशः भ्रमः जायते इति कृत्वा सादृश्यस्य अध्यासं प्रति कारणत्वं नास्ति। यत्र सादृश्यस्य नियतपूर्ववृत्तित्वं दृश्यते तत्र सादृश्यस्य दोषविधया वा संस्कार उद्बोधकत्वेन वा उपयोगः अस्माभिः क्रियते, किन्तु सादृश्यं नास्ति इत्येतावता अध्यासो न भवति इति न। संस्कार उद्बोधकं तत्र अन्यत् किञ्चित् स्यात्, दोषः तत्र अन्यः कोऽपि स्यात्, सादृश्य अभावेऽपि निरुपाधिकभ्रमः भवितुम् अर्हति। तदर्थं का तर्हि सामग्री अपेक्षिता इत्युक्ते तत्र तत्र भ्रमेषु अस्माभिः राग पित्तोद्रेक काचकामलादि सामग्र्यन्तरमस्ति इति दृष्टम् अस्ति। तादृशसामग्री अस्ति चेत् अध्यासो भवति। आत्मानात्मनोरध्यासं प्रति कापि सामग्री एव नास्ति इत्युक्ते अविद्याख्या सामग्री तत्र वर्तते इति सिद्धान्तिना प्रत्युत्तरम् उच्यते। अविद्याख्या सामग्री अस्ति इत्यतः आत्मानात्मनोः इतरेतराध्यासो भवति। तदानीं पूर्वपक्षिणा एका शङ्का उत्थाप्यते, भोः भवदुक्तं यत् अज्ञानं
भवदभिप्रेताया अविद्या तस्याः स्वरूपं विप्रतिपन्नं वर्तते तस्याः अभावरूपत्वं वा भावरूपत्वं वा इत्यत्र दार्शनिकानां मतिभेदो वर्तते तर्हि विप्रतिपन्नायाः अविद्यायाः कारणत्वं स्वीकृत्य किं प्रयोजनं तदपेक्षया अध्यासस्य अपलापः भवतु इत्युक्ते सिद्धान्तिना तत्र समाधानं दत्तम् प्रत्यगात्मसत्तामात्रमुपजीव्य तदीय चिद चिदानंद आच्छादकत्वेन व्यवस्थितस्य अनादेः प्रत्यक्षस्य अपलाप अयोगात् अत्र एकः प्रश्नः आसीत् अज्ञानस्य प्रत्यक्षत्वं वर्तते सर्वैः अज्ञानम् अनुभूतं वर्तते अतः अनुभूतस्य तस्य अपलापः कर्तुं न शक्यते यद्यपि अज्ञानस्य भावत्वं वा अभावत्वं वा इत्यत्र विप्रतिपत्तिरस्तु किन्तु कस्मिंश्चित् पदार्थे विप्रतिपत्तिः अस्ति इत्येतावता सः पदार्थः नाङ्गीकर्तव्यः इति न विप्रतिपत्तिं वारयितुं विचारः कर्तव्यः इत्येव साम्प्रदायिकानां पन्थाः वर्तते अन्यथा आत्मस्वरूपं कीदृशम् इत्यत्रापि महती विप्रतिपत्तिरस्ति इत्येतावता किम् आत्मा निराक्रियते अस्माभिः सर्वानुभवसिद्धस्य आत्मनः साक्षिणः निराकरणं कर्तुं न शक्यते स्वरूपे विप्रतिपत्तिरस्ति वा विचारेण संशयस्य वारणार्थं प्रयत्नं कुर्मः प्रकृतेऽपि तथैव प्रत्यक्षसिद्धस्य अज्ञानस्य अपलापं न कुर्मः अज्ञानस्य स्वरूपं कीदृशं भावत्वं वर्तते वा अभावत्वं वर्तते वा इत्येतत् सर्वं विचारेण निश्चिनुमः वयम् इति स्थितिः अस्मिन् प्रसङ्गे ग्रन्थकारैः एकं पदं प्रयुक्तम् अस्ति तदीय चिदानन्द आच्छादकत्वेन अस्य पदस्य व्याख्यानावसरे मया उक्तम् आसीत् अज्ञानम् आत्मानम् आवृणोति अज्ञानम् आत्मानम् आच्छादयति इदं सत्यं किन्तु आत्मनः अंशत्रयं वर्तते किल सदंशः चिदंशः आनन्दांशः तत्र मूलाज्ञानेन सदंशावच्छिन्नस्य आत्मनः आवरणं न क्रियते किन्तु चित्त्वावच्छिन्नम् आनन्दत्वावच्छिन्नम् आत्मानम् आवृणोति मूलाज्ञानम् एतद्विषये किञ्चित् काचित् जिज्ञासा आसीत् अतः परिच्छिन्नत्वहेतूपपत्तिः इत्यस्मिन् प्रकरणे मधुसूदनश्रीचरणैः किं लिखितम् इति किञ्चित् अहं दिक्प्रदर्शनं करोमि अनन्तरं भवन्तः एव विस्तरेण एतत् अवगन्तुं शक्नुवन्ति तत्र एतादृशः सन्दर्भः अस्ति सदर्थस्य ब्रह्मणः चाक्षुषत्वम् अस्ति न वा घटस्सन् मठस्सन् इत्यत्र सत्त्वानुविद्धत्वेन घटादिकं प्रतीयते सर्वत्रापि सत्त्वम् अनुगततया प्रतीयते इदञ्च घटगतं सत्त्वं वा ब्रह्मणस्सत्त्वं वा इत्युक्ते ब्रह्मणस्सत्त्वमेव घटगततया प्रतीयते घटः सति अध्यस्तो वर्तते अतः सन्निष्ठो धर्मः सत्त्वं घटगततया प्रतीयते इति उक्तं तदुपरि प्रश्नः सङ्घटः इत्यत्र यदि ब्रह्मनिष्ठं सत्त्वं प्रतीयते घटस्सन् इत्यत्र सदंशः ब्रह्म यदि वर्तते तर्हि चाक्षुषत्वं कथम् चक्षुर्जन्यवृत्त्या तत्र किम् आवरणस्य भङ्गः क्रियते वा इति प्रश्नः तत्र एतादृशम् उत्तरम् अस्ति किम् उत्तरम् इत्युक्ते अहं साक्षात् तत्रत्यां पङ्क्तिं पठामि तत्रैव मदुक्तस्य प्रमेयविशेषस्य मूलम् अस्ति इति कृत्वा सदात्मना न ब्रह्मणः मूलाज्ञानेन आवृतत्वम् किन्तु घटाद्यवच्छिन्नशक्त्यज्ञानेन एव अस्य व्याख्यानम् अस्माकं गुरुचरणैः कृतम् अनन्तरं चन्द्रिकाम् अपि अवलोकितवान् अहं तत्रापि अयं विचारः अस्ति मूलाज्ञानं ब्रह्मणः सदंशं न आवृणोति किन्तु चिदंशम् आनन्दांशञ्च आवृणोति सदंशस्य आवरणम् अस्ति किन्तु तत् तूलाज्ञानेन क्रियते
तूलाज्ञानं तु चक्षुरादिजन्यवृत्त्या एव अपगच्छति, तदर्थं तत्त्वमस्यादि महावाक्यजन्य अखण्डाकारा अन्तःकरणवृत्तिः नापेक्षिता। मूलाज्ञानस्य निवृत्त्यर्थं तत्त्वमस्यादि महावाक्यजन्य अखण्डाकारा अन्तःकरणवृत्तिरपेक्षिता। तर्हि तादृशः ब्रह्मसाक्षात्कारः अस्ति चेत् मूलाज्ञानस्य निवृत्तिः, तूलाज्ञानस्य निवृत्तिः तु चक्षुरादिजन्यवृत्त्या अपि भवति। इदम् अस्मिन् सन्दर्भे अस्माभिः नूतनतया अवगतम् आसीत् यत् ब्रह्मणः अंशत्रयं यत् वर्तते, सदंशः चिदंशः आनन्दांशः, तत्र सदंशस्य भानं चाक्षुषवृत्तौ अपि भवति, यतोहि ब्रह्मणः सदंशः मूलाज्ञानेन न आवृतः किन्तु तूलाज्ञानेन आवृतः। तच्च तूलाज्ञानं चक्षुरादिजन्यवृत्त्या अपि अपगच्छति, अतः घटः सन् इति चाक्षुषं ज्ञानम् उपपद्यते। यद्यपि तस्मिन्नेव ब्रह्मणि यस्मिन् घटः अध्यस्थः वर्तते तत्र चिदंशः अपि वर्तते, किन्तु चित्त्वावच्छिन्नस्य ब्रह्मणः आवरणं तु मूलाज्ञानेन क्रियते, आनन्दत्वावच्छिन्नस्य ब्रह्मणः आवरणं मूलाज्ञानेन क्रियते। मूलाज्ञानस्य निवृत्तिस्तु तत्त्वमस्यादि महावाक्यजन्यया अखण्डाकार अन्तःकरणवृत्त्यया एव भवति। इदं तत्र अस्माभिरवगतमासीत्, इदमेव ह्यः अहं वक्तुम् इष्टवान्, किञ्चित् सन्दर्भम् इदानीं स्मारितवान्। पश्यन्तु तत्र पदं कीदृशमासीत्, तदीयचित् आनन्द आच्छादकत्वेन व्यवस्थितस्य अनादेः प्रत्यक्षस्य अपलाप अयोगात्। अत्र केचन अंशाः अवश्यम् अस्माभिः विचारणीयाः सन्ति, इत्युक्ते अज्ञानं यद्यपि प्रत्यक्षेण इत्युक्ते साक्षिवेद्यं, तथापि तस्य अनादित्वं वर्तते, भावरूपत्वं वर्तते, एतत् सर्वं तु पृथगेव विचारणीयं, विचारितञ्च अस्ति अस्मिन् ग्रन्थे। इतः परं किञ्चित् पुटचतुष्टयानन्तरम् अज्ञानस्य भावरूपत्वम् अनादित्वम् इति सर्वोऽपि विचारः आगच्छेत्, इदं पृथग् विचारणीयं। प्रकृते तु अस्माभिः किं ज्ञातव्यम्, अस्मिन् सन्दर्भे एतावदेव ज्ञातव्यम् अस्ति, अज्ञानस्य स्वरूपे विप्रतिपत्तिरस्ति इत्येतावता अज्ञानस्य अध्यासं प्रति कारणत्वं मास्तु, तदपेक्षया अध्यासस्यैव अपलापं कुर्मः इति साम्प्रदायिकः पन्थाः न, अन्यथा प्रत्यगात्मा अपि अपलप्येत इति ग्रन्थकारेण उक्तम्। एतदनन्तरम् अस्माभिः अध्यासस्य नैसर्गिकत्वं कीदृशम् इति अवगतम्। प्रवाहतः अनादित्वं वर्तते अध्यासस्य, भोक्तृत्वं विना कर्तृत्वं न उपपद्यते, कर्तृत्वं विना किं चक्रकमासीत् तत्र, सॉरि, यावत्पर्यन्तं कस्यचित् वस्तुनः उपभोगः न कृतः तावत्पर्यन्तं तस्मिन् वस्तुनि रागादिकं न जायते, यदि रागादिकं न जायते तर्हि कर्तृत्वं न आयाति, यदि कर्तृत्वं नास्ति तर्हि भोक्तृत्वं न आयाति, भोक्तृत्वम् अपेक्षितं चेत् आदौ तेषां पदार्थानाम् उपभोगः कृतः स्यात्। इदं यद् भोक्तृत्वं तदपि पूर्वभोक्तृत्वसापेक्षम्। तर्हि इदं यत् चक्रं तत् अनादिकालात् प्रवर्तते, भोक्तृत्वम् अस्ति इति कृत्वा केचन विषयाः भुज्यन्ते, तेषां विषयाणां भोगो जातः इति कृत्वा पुनः तस्मिन् विषये रागो भवति, रागः अस्ति चेत् तत् प्राप्तुं यत्नं करोति, पुनः तत्कर्म करोति चेत् तस्य फलरूपेण ते विषयाः प्राप्यन्ते, भोक्तृत्वं पुनरायाति। अतः प्रवाहतः अनादित्वम् अध्यासस्य वर्तते, इदमेव नैसर्गिकत्वं भाष्यकाराणां विवक्षितम् अस्ति। इदम् अस्माभिः ह्यः अन्ततो गत्वा दृष्टम् आसीत्, अद्य अग्रिमं विचारं पश्यामः। सत्यानृते मिथुनीकृत्य इति भाष्यपङ्क्तेः अंशस्य अद्य प्रथमतः व्याख्यानं क्रियते। भामत्यामपि प्रायः एतादृशमेव व्याख्यानमस्ति, मिथुनीकरणम् इत्यस्य अन्यादृशः अर्थः भामतीकाराणाम् अभिमतः स्यान्नाम, किन्तु सङ्गतिस्तु एतादृशी एव अस्ति। पश्यन्तु अत्यन्तं सरलः विचारः, वेदान्तिनं कञ्चित् पृच्छन्तु भवन्तः, भवतां मते देहादिकं मिथ्या न वा?
अथवा देहादेहे वास्तविकत्वम् अस्ति न वा, देहादेहे वस्तुत्वम् अंगीक्रियते न वा इत्युक्ते वेदान्तिनः वदेयुः देहादिकम् अवास्तविकम्, तत्र वस्तु तत्त्वं नास्ति, सत्त्वं नास्ति इति वदेयुः। तर्हि अवस्तुत्वादेव देहादेहे अवस्तुत्वादेव तेषाम् आरोपः नैव कर्तुं शक्यते। किं शशविषाणं कुत्रचित् आरोपयितुं शक्यते? किं वन्ध्यापुत्रस्य भ्रमो भवति, वन्ध्यापुत्रविषयकः भ्रमो भवति? नैव भवति। असत्पदार्थस्य आरोपः न उपपद्यते। भवतां मते देहादीनां वास्तविकत्वं नास्ति, तर्हि तेषाम् अवस्तुत्वादेव आरोपः न उपपद्यते इति पूर्वपक्षः कश्चिदस्ति। तत्र देहादीनाम् अवस्तुत्वं वर्तते इत्युक्ते वस्तुभिन्नत्वं वर्तते इत्याशयः। आदौ तावत् वस्तुत्वं नाम किम् इति ज्ञातव्यं। सर्वैः अस्माभिः ज्ञायते यैः वेदान्तसारः पठितः स्यात्, वस्तुनि अवस्तुनः आरोपः अध्यारोपः इति पठितं किल। तत्र किं नाम वस्तु? त्रिकाल अबाध्यं वस्तु इत्युच्यते। सिद्ध्यादिकं पठितं चेत् त्रैकालिकनिषेध अप्रतियोगी यः पदार्थः स पदार्थः वस्तु इति उच्यते। देहादीनां वस्तुत्वं नास्ति, वस्तुभिन्नत्वमस्ति इत्युक्ते असत्त्वमस्ति इति मत्वा पूर्वपक्षी एतादृशं प्रश्नं करोति। कः प्रश्नः? देहादेहे अवस्तुत्वात् कथम् आरोपः इति। समाधानं किम्? समाधानम् अत्यन्तं सरलम्। वस्तुभिन्नत्वम् अस्ति इत्येतावता असत्त्वम् आयाति इति न, अस्माकं तु व्यवहारार्थं त्रयः पदार्थाः सन्ति, सत् असत् मिथ्या चेति। यः पदार्थः सत् न, सः अवश्यमेव असत् भवेत् इति कोऽपि नियमो नास्ति। अस्माकं मते तृतीयः प्रकारः एकः वर्तते, मिथ्यापदार्थः सः भवति यत्र सत्त्वमपि नास्ति असत्त्वमपि नास्ति, यः सद्भिन्नः असद्भिन्नश्च। तर्हि देहादीनां वस्तुभिन्नत्वम् अस्ति इत्येतावता अत्यन्त असत्त्वम् अस्ति, अत्यन्त असतः कथमारोपः इति तव प्रश्नः। उत्तरं किम्? अत्यन्त असत्त्वं नाङ्गीक्रियते, किन्तु अत्यन्त असतां सत्त्वेन प्रतीतिरेव न भवति। देहादिकं प्रतीयते खलु, अस्माकं तु तत्र प्रतीतिरपेक्षिता, प्रतीतिः अपेक्षिता। तदानीं प्रतीत्या कश्चित् संस्कारो जायते, सः आत्मनि वा अन्तःकरणे वा तिष्ठति, कालान्तरे तस्य संस्कारस्य उद्बोधो भवति, पुनरपि अध्यासो भवति इति इयम् अयं प्रवाहः अस्माकम् अपेक्षितः अस्ति। अतः अनृतस्य अत्यन्त असत्त्वं वर्तते इति न, अनृतस्य प्रतीतिर्भवति इति उपपादयितुम् अग्रिमः ग्रन्थः। प्रायः सदृशः सन्दर्भः तत्र भामत्यामपि आसीत्। पश्यन्तु, न च देहादेहे अवस्तुत्वात् अनारोप इति वाच्यं, देहादेहे अवस्तुत्वात् आरोपो न भवति इति न च वाच्यं। कुतः? प्रतीतिमात्रेण आरोप्यत्वसिद्धौ वस्तुसत्तायाः अप्रयोजकत्वात् इति। भोः, अस्माकं तु आरोपार्थं प्रतीतिमात्रम् उपयुज्यते। तत्र भामत्याम् एका समीचीना पङ्क्तिरस्ति, तां पङ्क्तिं पठामि, अर्थः अवगन्तुं शक्येत इति मम भाति। आरोप्यस्य प्रतीतौ सत्यां पूर्वदृष्टस्य समारोपः, समारोपनिबन्धना च प्रतीतिः इति दुर्वारं परस्पराश्रयत्वम् इति एकः यः प्रश्नः अस्ति सः प्राक्तनपङ्क्तौ अस्माभिः समाहितः वर्तते। कश्चित् क्रमः विलक्षणः अस्ति भामत्याम् अत्र च। इदानीं मम किं विवक्षितम् अस्ति इत्युक्ते, आरोप्यस्य प्रतीतिमात्रम् उपयुज्यते, न वस्तुसत्ता। अतः वस्तुभिन्नत्वम् अस्ति चेदपि तद्विषयकः आरोपो न भवति इति न आशयः। वस्तुसत्तायाः अप्रयोजकत्वात् आरोपणार्थं प्रयोजकत्वं वस्तुसत्तायाः नास्ति, किन्तु प्रतीतेः वर्तते। पश्यन्तु, इदमेव सत्यानृतयोः मिथुनीकरणम्। एकः पदार्थः सत्यः भवेत्, अन्यः पदार्थः अनृतः भवेत्,
आंध्रतत्वं नाम अत्यंत असत्त्वं इति न विवक्षितं अस्ति, किन्तु अस्मदभिमतं मिथ्यात्वं एव विवक्षितं अस्ति। कश्चित् अनृतः पदार्थः अपेक्षितः इत्युक्ते मिथ्याभूतः पदार्थः अपेक्षितः। तदेव उदाहरणेन स्पष्टं कुर्वन्ति, इदं रजतम् इत्यादौ हि सत्यानृतयोः शुक्तिरजतयोः तादात्म्यम् अध्यस्यते। तत्र अधिष्ठानस्य सत्यत्वम् अपेक्षितम्, आरोप्यस्य अनृतत्वम् अपेक्षितम्। तत्रापि अग्रे अस्मिन् विषये एकः प्रश्नः अस्ति, अद्य एव वयं तं प्रश्नम् अपि पश्यामः। कः प्रश्नः इत्यस्य किञ्चित् सूचनम् अधुना करोमि। परस्पराध्यासः वक्तव्यः खलु, पुरोवर्तिपदार्थस्य रजते अध्यासः वक्तव्यः, रजतस्य पुरोवर्तिनि पदार्थे अध्यासः वक्तव्यः, परस्परम् अध्यासो वक्तव्यः अस्ति। एतद्विषये एकः प्रश्नः अचिरादेव भविष्यति। इदं रजतम् इत्यादौ हि सत्यानृतयोः शुक्तिरजतयोः तादात्म्यम् अध्यस्यते। इदं सत्यानृतमिथुनीकरणं, सत्यस्य सत्यानृतयोः तादात्म्यम् अध्यस्यते। इदं कस्य अर्थः? सत्यानृतमिथुनीकरणम् इत्यस्य अर्थः। भामत्यां तु अन्यादृशः अर्थः अस्ति, सः अत्र न स्वीकर्तव्यः। अत्र मध्ये एका अवान्तरशङ्का, सत्ययोरेव खलु अध्यासः अस्ति इति एका शङ्का। तदर्थं स्थलम् एकं प्रदर्शयन्ति केचन, बहुदूरे एकस्यामेव पङ्क्तौ, इयं मदीया भाषा, एकस्यामेव पङ्क्तौ इत्युक्ते इन अ स्ट्रेट लाइन इति मम विवक्षितम् अस्ति, वृक्षद्वयं वर्तते। वस्तुतः वृक्षद्वयं वर्तते, किन्तु अस्माकं भ्रान्तिर्भवति, एको वृक्षः। तर्हि वृक्षद्वयस्य अध्यासो जातः, वृक्षद्वयमपि सत्यं, सत्य अनृतयोः कुत्र अध्यासः? सत्ययोरेव एकत्वम् इदानीम् अस्माभिः अवगम्यते इति स्थितिः, सत्ययोरेव अध्यासः। कथं भवता उच्यते सत्यानृतयोः मिथुनीकरणं वर्तते इति? सत्ययोरेव एकत्वं तत्र प्रतीयमानमस्ति मम इत्युक्ते तत्र इदं समाधानं, तत्रापि सत्यानृतयोः मिथुनीकरणम् अस्ति। सत्यद्वयं वर्तते तत्र, वृक्षद्वयं वर्तते, वृक्षद्वयम् अपि सत्यं वर्तते। तर्हि सत्ययोः द्वयोः वृक्षयोः आनृतस्य ऐक्यस्य अध्यासः तादृशस्थले वर्तते। वृक्षद्वयम् एकम् इति प्रतीयते खलु, किं तत्र अध्यस्थं? सत्ययोः वृक्षयोः तत्र अध्यासो, परस्परम् अध्यासो न जातः, किन्तु सत्यौ वृक्षौ अधिष्ठानत्वेन अभिमतौ, तयोः सत्यत्वं वर्तते। आरोप्यं किम्? ऐक्यम्, अभेदः आरोपणीयः वर्तते, सः अनृतः वर्तते, अविद्यमानो वर्तते इति स्थितिः। इदानीं पङ्क्तिं पठामि, अर्थः अवगन्तुं शक्यते। सङ्गतिं स्मरन्तु, अध्यासस्थले सर्वत्रापि सत्यानृतयोः मिथुनीकरणं वर्तते। किं? बहुना सत्यानृतमिथुनीकरणम् एव अध्यासः, सत्यानृतमिथुनीकरणम् अध्यासस्य अव्यभिचरितं लक्षणम् इति केनचित् प्रतिपादितं। तदुपरि अनेन केनचित् प्रश्नः क्रियते, भोः सत्ययोरेव अध्यासः अपि दृश्यते खलु इत्युक्ते तथा न, सत्ययोः अनृतस्य अभेदस्य तत्र अध्यासो वर्तते इति समाधानं। पश्यन्तु, न च दूरस्थवनस्पत्योः सत्ययोरेव तादात्म्यमध्यस्यते इति वाच्यं, तत्रापि सत्ये सति एव वृक्षद्वये अधिष्ठाने अनृतस्य एकत्वधर्मस्य अध्यासात्। अत्र एकत्वम् इत्युक्ते संख्या न विवक्षिता अस्ति, यतोहि प्रत्येकस्मिन् वृक्षे एकत्वसंख्या वर्तते एव, अतः अत्र एकत्वम् इत्यनेन अभेदः विवक्षितः अस्ति, अभेदस्य तत्र अध्यासः वर्तते। पश्यन्तु, यदि सत्यानृतयोः मिथुनीकरणम् अध्यासः इति न उच्यते, सत्ययोरपि अध्यासः इति यदि उच्येत, तर्हि एकम् अनिष्टं प्रदर्शयन्ति, नीलो घटः इति प्रतीतिः वर्तते। तत्र मीमांसकानाम् अस्माकं मते नीलरूपस्य घटस्य च तादात्म्यं सम्बन्धः वर्तते, समवायः अस्माभिः नाङ्गीक्रियते। तादात्म्यं नाम भेदसहिष्णुरभेदः इत्यपि स्मरन्तु। तर्हि नीलो घटः इति प्रतीतिः वर्तते, नीलरूपम् अपि वास्तविकं, घटोऽपि वास्तविकः, नीलो घटः इति प्रतीतिरस्ति। किम् अयम् अध्यासः इत्युच्यते? अयम् अध्यासो न, यतोहि सत्ययोरेव मिथुनीकरणम् अध्यासः इति न उच्यते, सत्य अनृतयोः मिथुनीकरणम् अध्यासः। यदि तत्
लक्षणं न स्वीक्रियेत तर्हि अयं दोषः कः दोषः अन्यथा वस्तुनोः गुणगुणिनोरपि तादात्म्य अध्यास अध्य तादात्म्यस्य अध्यस्तत्व प्रसंगा तत्रापि अध्यस्तत्व व्यवहारः स्यात् यदि सत्ययोः मिथुनीकरणम् अपि अध्यासः इति उच्येत तर्हि नीलो घटः इति स्थले अपि अध्यासत्वं व्यवह्रियेत तथा नास्ति इत्याशयः न च दूरस्थ वनस्पत्योः सत्ययोरेव तादात्म्यमध्यस्यते इति वाच्यं तत्रापि सत्येव वृक्षद्वये अधिष्ठाने अनृतस्यैव एकत्वधर्मस्य अध्यासात् अन्यथा वस्तुनोः गुणगुणिनोरपि तादात्म्यस्य अध्यस्तत्वप्रसङ्गात् इदं जातं सत्यानृते मिथुनीकृत्य अनेन भागेन किं विवक्षितम् अनृतस्यापि प्रतीतिरस्ति प्रतीतिमात्रम् अध्यासार्थम् उपयुज्यते वस्तुसत्तायाः अध्यासं प्रति प्रयोजकत्वं नास्ति इति सत्यानृते मिथुनीकृत्य इति भाष्य अंशस्य तत्र अर्थो जातः इतः परम् एकः विलक्षणः विचारः अस्ति कदाचित् पङ्क्तिसमन्वये क्लेशोऽपि स्यात् किन्तु सम्यक् श्रद्धया श्रोतुम् प्रयत्नं कुर्वन्तु अहमपि यथासम्भवं सरलया भाषया वक्तुं प्रयत्नं करोमि आदौ अत्यन्तं प्रधानः एकः अंशः उच्यते पश्यन्तु विचारः एतावानेव अस्ति परस्पराध्यासः अस्माभिः वक्तव्यः आत्मानात्मनोः इतरेतराध्यासः आत्मनि अनात्मनः अध्यासः अनात्मनि आत्मनः अध्यासः इदं रजतम् इत्यत्रापि परस्परमध्यासो वक्तव्यः रजतस्य इदं पदार्थे अध्यासः इदं पदार्थस्य रजते अध्यासः अयमेव इतरेतराध्यासपदेन अस्माकं विवक्षितः अस्ति किन्तु पश्यतु अत्र कः क्लेशः आत्मा अनात्मनि अध्यस्यते इति यदि स्वीक्रियते तर्हि आत्मनः मिथ्यात्वं खलु स्यात् अध्यस्तं सर्वं मिथ्या इति स्थितिः अनात्मा आत्मनि अध्यस्यते इति उच्यते चेत् कोऽपि क्लेशो नास्ति अनात्मनः मिथ्यात्वम् अस्माकम् इष्टमेव किन्तु इतरेतराध्यासः अस्ति परस्पराध्यासः अस्ति इत्युक्ते आत्मापि अनात्मनि अध्यस्तो भवति इदं पदार्थोऽपि रजते अध्यस्तो भवति तर्हि इदं पदार्थस्यापि मिथ्यात्वं स्यात् द्वयोरपि मिथ्यात्वम् अस्ति चेत् सत्यानृतयोः मिथुनीकरणं जातं वा तत् आनृतयोरेव मिथुनीकरणं जातम् आत्मापि अनात्मनि अध्यस्तो वर्तते अनात्मापि आत्मनि अध्यस्तो वर्तते द्वयोरपि अध्यस्तत्व अविशेषात् अनृतत्वमेव वर्तते सत्यः पदार्थः कः तर्हि अवशिष्यते अधिष्ठानस्य सत्यत्वं खलु अस्माकं मते अपेक्षितं सत्ये अधिष्ठाने अनृतस्य आरोपः कर्तव्यः खलु इतरेतराध्यासः इत्युक्ते द्वयोरपि अनृतत्वम् अस्ति कथं सत्यानृतयोर्मिथुनीकरणम् इति प्रश्नः अस्ति ग्रन्थे नास्ति अहं द्वयोः सङ्गतिं योजयितुं प्रयत्नं कुर्वन्नस्मि पश्यन्तु साक्षादत्र एकः प्रमेयविशेषः व्युत्पादितः अस्ति ग्रन्थकारैः आदौ उदाहरणं वदामि तदानीं दार्ष्टान्तिकम् अवगन्तुं शक्येत इति भाति इदं रजतम् इति भ्रमस्थलम् अस्ति वेदान्तपरिभाषायाम् अनिर्वचनीयख्यातिः यत्र निरूपिता अनिर्वचनीयस्य रजतस्य उत्पत्तिः यत्र निरूपिता तत्र यदि व्याख्यानादिकम् अवलोक्येत तर्हि अयम् अंशः अत्यन्तं स्पष्टः अस्ति पञ्चकम् अध्यस्यते केवलं रजतस्य अध्यासो न रजतावच्छेदेन किं किम् अध्यस्यते इदमवच्छेदेन किं किम् अध्यस्यते इति पश्यन्तु इदमवच्छेदेन रजतम् अध्यस्यते रजतसंसर्गोऽप्यध्यस्यते अहं पञ्चकम् अध्यस्यते इति वक्तुं मम आरम्भो नास्ति अहं केवलम् इदं वक्तुम् इच्छामि परस्पराध्यासः अस्ति इत्यस्य कोऽर्थः इदं रजतम् इति स्थलम् अंशद्वयं वर्तते इदमंशः रजतांशः इदमवच्छेदेन रजतं स्वरूपेण अध्यस्यते
रजत संबंधोपि रजत संसर्गोपि अध्यस्यते। रजतावच्छेदेन इदं पदार्थस्य स्वरूपेण अध्यासो नास्ति किन्तु इदं पदार्थ संसर्गमात्रं रजते अध्यस्यते इति अस्माकं विवक्षा। पश्यन्तु स्वरूपेण अध्यासः संसृष्टरूपेण अध्यासः इति पदद्वयस्य अर्थः अस्माभिः ज्ञातव्यः। रजतं स्वरूपेण अध्यस्यते इति कृत्वा रजतं मिथ्या। रजतं इदं पदार्थे स्वरूपेण अध्यस्यते। इदं पदार्थस्तु रजते स्वरूपेण न अध्यस्यते किन्तु संसृष्टरूपेण अध्यस्यते। अर्थात् इदं पदार्थ संसर्गः रजते अध्यस्यते। यदि इदं पदार्थस्यापि स्वरूपेण रजते अध्यासः अस्ति इति स्वीक्रियेत तर्हि अनन्तरम् इदं पदार्थस्यापि बाधो भवेत् किन्तु रजतस्यैव बाधो भवति। इदं पदार्थस्य बाधो न भवति। पुरोवर्ति पदार्थः पूर्वं यथा आसीत् इदानीमपि तथैव वर्तते। बाधः कस्य जातः? इदं पदार्थस्य संसर्गः रजते आरोपितः सः संसर्गः बाधितो भविष्यति। इदं पदार्थः बाधितो नास्ति तर्हि अस्माभिः किं ज्ञातव्यम्? रजतं स्वरूपेणापि अध्यस्यते रजतसंसर्गोऽपि अध्यस्यते किन्तु इदं पदार्थस्य संसर्गमात्रम् अध्यस्यते इदं पदार्थः स्वरूपेण रजते नाध्यस्यते। यद्यपि परस्पराध्यासः मया वक्तव्यः किन्तु अनृतस्य स्वरूपेणापि अध्यासः अस्ति इति विशेषः। सत्यस्य तु स्वरूपेण अध्यासो नास्ति संसृष्टरूपेण अध्यासः अस्ति इति बोधयितुम् अग्रिमः ग्रन्थः अस्ति। दार्ष्टान्तिके किं वक्तव्यम्? अनात्मा आत्मनि स्वरूपेण अध्यस्यते संसृष्टरूपेण अपि अध्यस्यते। आत्मा तु स्वरूपेण न अध्यस्यते केवलम् आत्मसंसर्गमात्रम् अनात्मनि अध्यस्यते। अतः आत्मनः सत्यत्वं संरक्षितुं शक्यते। आरोप्यस्य अनात्मनस्तु स्वरूपेणाप्यध्यासो अस्ति इति कृत्वा तस्य मिथ्यात्वमेव स्वीक्रियते इति अयम् अंशः इतः परं ग्रन्थकारेण प्रथमतः व्युत्पादितः वर्तते। अहं पङ्क्तिं पठामि पुनरपि तस्य अर्थं ज्ञातुं प्रयत्नं कुर्मः। पश्यन्तु यद्यपि आत्मानात्मनोः अन्योन्यस्मिन् अन्योन्यतादात्म्याध्यासः समानः तथापि आत्मनः संसृष्टरूपेण एव अध्यासः न तु स्वरूपेण इति सत्यत्वम्। अनात्मनस्तु स्वरूपेणापि अध्यासः इति अनृतत्वम्। इदं वाक्यं श्रुत्वैव मया संगतिः योजयितुं प्रयत्नः कृतः। सत्यानृतयोः मिथुनीकरणम् अध्यासः इति वक्तव्यं किल। यदि परस्परम् अन्योन्यतादात्म्याध्यासः अस्ति इति अस्माकं विवक्षा स्यात् तर्हि द्वयोरपि अनृतत्वम् आगच्छति। आत्मनः अपि आरोप्यत्वम् अस्ति अनात्मनः अपि आरोप्यत्वम् अस्ति द्वयोरपि अनृतत्वम् एव किल। तर्हि अनृतयोः परस्परम् अध्यासः एव उक्तः स्यात्। कथं भगवत्पादैरुक्तं सत्यानृतयोः मिथुनीकरणम् इति शङ्कायाम् इदं समाधानम्। एकस्य सत्य यद्यपि परस्पराध्यासो वर्तते तथापि एकस्य सत्यत्वं वक्तव्यं तद्भिन्नस्य अनृतत्वं वक्तव्यं। कथमिदं वक्तुं शक्यते? द्वयोरपि यदि स्वरूपेण अध्यासः स्यात् तर्हि द्वयोरपि बाधः स्यात् द्वयोरपि मिथ्यात्वं स्यात् किन्तु तथा नास्ति। आत्मनः सत्यत्वं कुतः? आत्मा अनात्मनि स्वरूपेण न अध्यस्यते किन्तु आत्मसंसर्गमात्रम् अध्यस्यते। इदमेव प्रकारान्तरेण वक्तव्यं चेत् आत्मा संसृष्टरूपेण अध्यस्यते। आत्मा संसृष्टरूपेण अध्यस्यते इति वाक्यस्य आत्मसंसर्गः अध्यस्यते इत्येव अर्थः। आत्मनः स्वरूपेण अध्यासो नास्ति किन्तु संसृष्टरूपेण अध्यासः अस्ति। स्वरूपेण अध्यासो नास्ति इति कृत्वा तस्य सत्यत्वे हानिः कापि नास्ति। आत्मनः सत्यत्वं तथैव अस्ति। अनृतपदार्थः तथा न, अनात्मा तथा न, तस्य तु स्वरूपेणापि अध्यासः अस्ति। अपि कारेण किं सूचितं?
संसृष्ट रूपेण तु अस्त्येव स्वरूपेणापि अस्ति, अतः तस्य मिथ्यात्वम् उपपद्यते, अतः तस्य अनृतत्वम् उपपद्यते, इदं दृष्टान्तेपि तथैव, इदमि पदार्थे रजतं स्वरूपेणाप्यध्यस्ति। इतोपि एकं स्मरन्तु, यदा मया उदाहरणमुच्यते तदानीं पुरोवर्ति पदार्थे इदं पदार्थे इति व्यवह्रियते, किन्तु वस्तुस्थितिः का, इदमवच्छिन्न चैतन्ये इदं सर्वम् अध्यस्यते, इदं तु न विस्मर्तव्यं, बोधसौकर्याय पुरोवर्ति पदार्थे अध्यस्यते इति वयं वदामः, किन्तु अधिष्ठानत्वं तु चैतन्यस्यैव इति शास्त्रं यदा गाम्भीर्येण पठामः तदानीं मनसि भवेत्, अहमिदं ज्ञात्वैव औपचारिकं गौणप्रयोगं कुर्वन्नस्मि इति किञ्चित् जानन्तु भवन्तः। पुरोवर्ति पदार्थे रजतं स्वरूपेणापि अध्यस्यते, रजतसंसर्गोऽपि अध्यस्यते, किन्तु रजते इदं पदार्थः स्वरूपेण न अध्यस्यते, इदं पदार्थस्य संसर्गमात्रम् अध्यस्यते, अतः इदं पदार्थः सत्यः भवति, रजतं तु अनृतं भवति, इत्थं सत्यानृतयोः मिथुनीकरणं प्रकृते विवक्षितम् अस्ति इति बोधयितुम् इयं पङ्क्तिः। पुनः पठामि, पश्यन्तु। यद्यपि आत्मानात्मनोः अन्योन्यस्मिन् अन्योन्यतादात्म्याध्यासः समानः, तथापि आत्मनः संसृष्टरूपेण एव अध्यासः न तु स्वरूपेण इति कृत्वा सत्यत्वम्, अनात्मनस्तु स्वरूपेणापि अध्यासः इति कृत्वा अनृतत्वम्। इदं जातम्। इदं स्वीकृत्य इतः परम् एकः समीचीनः प्रश्नः अस्ति, पश्यन्तु। सत्यानृतयोः तादात्म्याध्यासः अस्ति, सत्यानृतयोः परस्परं तादात्म्याध्यासः अस्ति, तादात्म्याध्यासः अस्ति इत्युक्ते तादात्म्यं प्रतीयते। उदाहरणार्थं किं स्वीकुर्मः, अहं मनुष्यः, अहं स्थूलः, अहं कृशः, अहं ब्राह्मणः इति इमे सर्वेपि तादात्म्याध्यासस्य दृष्टान्तत्वेन अस्माभिः स्वीकर्तुं शक्यन्ते। तत्र अहम् इति सत्यस्य आत्मनः निर्देशो वर्तते, तत्र मनुष्यत्वं वा कृशत्वं वा ब्राह्मणत्वं वा स्थूलत्वं वा एते सर्वेपि देहधर्माः सन्ति, किन्तु इदानीम् अहं स्थूलधर्मवान् इति प्रयोगः नास्ति किल, अहं स्थूलः, अहं मनुष्यः, अहं शरीरम् इति तु नास्ति, किन्तु अहं मनुष्यः इति व्यवहारः अस्ति। तर्हि यादृशः व्यवहारः अस्ति, आरोपे सति निमित्तानुसरणं न तु निमित्तमस्ति इत्यारोपः इति न्यायानुसारेण, अहं शरीरमिति कुतो नास्ति इति न प्रष्टव्यम्। यादृशः भ्रमः अस्ति तस्य का सामग्री स्यात् इति केवलम् अस्माभिः आलोचयितुं शक्यते। तर्हि इदानीं किं जातम् इत्युक्ते, आत्मानात्मनोः तादात्म्याध्यासो वर्तते। तादात्म्यं यत्र वर्तते तत्र तादात्म्यं नाम भेदसहिष्णुः अभेदः खलु तादात्म्यं। पश्यन्तु, अन्यदेकं स्थलं प्रदर्शयामि अहं, तत्र शुक्लः पटः इति एकं स्थलं, शुक्लरूपं तादात्म्यसम्बन्धेन पटे वर्तते इति वस्तुस्थितिः, किन्तु अस्माकं प्रतीतिः कीदृशी अस्ति, शुक्लः पटः इति प्रतीतिरस्ति, अनया प्रतीत्या अभेदः विषयीक्रियते, किन्तु अन्यादृशी अपि भेदावगाहिनी प्रतीतिरपि अस्ति, शुक्लरूपवान् पटः, पटे शुक्लरूपं, द्विविधापि प्रतीतिरस्ति, शुक्लः पटः इति अभेदोऽपि प्रतीयते, शुक्लवान् पटः, पटे शुक्लरूपम् इति भेदोऽपि प्रतीयते, इदं द्वयमपि उचितं, यतोहि गुणगुणिनोः तादात्म्यं किल, तादात्म्यं नाम भेदोऽपि अस्ति अभेदोऽपि अस्ति, भेदसहिष्णुरभेदस्तादात्म्यम् इत्युच्यते। तर्हि यथा तत्र शुक्लः पटः इत्यपि प्रतीतिरस्ति, पटे शौक्ल्यम् इत्यपि प्रतीतिरस्ति, शुक्लरूपवान् पटः इति प्रतीतिरस्ति, अभेदोऽपि विषयीक्रियते भेदोऽपि विषयीक्रियते, तद्वत् यदि आत्मानात्मनोः तादात्म्याध्यासः अस्ति तर्हि द्विविधापि प्रतीतिः स्यात्, भेदप्रतीतिरपि स्यात् अभेदप्रतीतिरपि स्यात् इति कश्चित् आक्षेपः। पश्यन्तु, अभेदप्रतीतिः मया उदाहृता, अहं मनुष्यः, अहं स्थूलः, अहं कृशः, अहं ब्राह्मणः इति सर्वापि प्रतीतिः अभेदम् अवगाहते इति कृत्वा अभेदप्रतीतिः, तादात्म्य एकदेशम् अभेदं विषयीकरोति इति यावत्। तर्हि भेदप्रतीतिरपि भवेत्, भेदप्रतीतिः कीदृशी, मम देहः, मम शरीरम्,
इत्यादि प्रतीतिरपेक्षिता। देहवान अहम्, देहेन्द्रियादिमान अहम्, शरीरवान अहम्, इत्यादि भेद प्रतीतिरपि स्यात्। यथा दृष्टान्ते शुक्लः पटः शुक्लवान् पटः शुक्लरूपवान् पटः इति द्विविधापि प्रतीतिरस्ति। तद्वत् आत्मानात्मनोः यदि तादात्म्याध्यासः अङ्गीक्रियते तर्हि द्विविधापि प्रतीतिः भवेत्। अहं मनुष्यः इत्यपि प्रतीतिः भवेत्, मम देहः इति वा, देहवान् अहम् इति वा भेदप्रतीतिः भवेत्, उभयथापि प्रतीतिर्भवेत् किल इति कस्यचित् शङ्का। किञ्चित् जागरूकतया शृण्वन्तु, इयं शङ्का इष्टापत्या परिहर्तुं शक्यते। इष्टापत्या परिहर्तुं शक्यते इत्युक्ते द्विविधापि प्रतीतिरस्ति इत्येव वक्तुं शक्यते। अहं मनुष्यः इति प्रतीतिरस्ति, मम देहः इति प्रतीतिर्नास्ति वा? इयमपि प्रतीतिरस्त्येव, सर्वेषाम् अनुभवसिद्धा एव। तर्हि कीदृशः तव प्रश्नः? इष्टापत्तिः खलु, एतादृशी प्रतीतिरपि स्यात् इत्युक्ते भवत्येव इति। यद्यपि इष्टापत्या परिहर्तुं शक्यते, किन्तु अन्यत् किञ्चित् विवक्षन्ति ग्रन्थकाराः, अतः इष्टापत्तिम् अनुक्त्वा अन्यादृशं भ्रामकम् एकं समाधानं दत्त्वा अग्रे स्वकीयं विषयं स्पष्टीकुर्वन्ति। सम्यक् स्मरन्तु, शुक्लः पटः शुक्लरूपवान् पटः इति यथा तत्र द्विविधापि प्रतीतिरस्ति, अभेदप्रतीतिः भेदप्रतीतिः इति द्विविधापि प्रतीतिरस्ति, तयोः गुणगुणिनोः तादात्म्यमस्ति इति कृत्वा। तद्वत् प्रकृतेपि आत्मानात्मनोः यदि तादात्म्याध्यासो भवेत् तर्हि द्विविधापि प्रतीतिः स्यात् किल इति आक्षेपः। उत्तरं किं वक्तव्यमासीत्? भवत्येव इष्टापत्तिः स्यादिति किम्? अस्त्येव प्रतीतिद्वयम् इति उत्तरं वक्तुं शक्येत, किन्तु इष्टापत्तिम् अनुक्त्वा प्रकारान्तरेण अग्रे विचारः प्रवर्तनीयः। तत्र किञ्चित् विवक्षितम् अस्ति ग्रन्थकारस्य इति कृत्वा अधुना तैः तत्र इष्टापत्तिः न उक्ता, अन्यादृशं समाधानम् उक्तमस्ति। का विवक्षा, कया विवक्षया एतत् समाधानं क्रियते इति वयं पठामः, किन्तु इदानीम् इष्टापत्तिः वक्तुं यत्र शक्यते स्म तत्र इष्टापत्तिस्तु न उक्ता इति प्रथमतः जानन्तु। अहं पङ्क्तिं पठामि, सरलः विचारः अस्ति। न च तयोः सत्यानृतयोः तादात्म्ये गुणगुण्यादौ इव भेदाभेदावभासेन शौक्ल्यवान् पटः इतिवत् देहेन्द्रियादिमानहम् इति वा, ममेदं देहादि इति वा प्रत्ययः शङ्कनीयः इति प्रत्ययः न च शङ्कनीयः इति अन्वयं कुर्वन्तु। तयोः आत्मानात्मनोः सत्यानृतयोः तादात्म्ये, भवदुक्तप्रकारेण तयोस्तादात्म्याध्यासो भवति इति यदि स्वीकुर्मः तर्हि गुणगुणिनोः तादात्म्ये सति यथा द्विविधापि प्रतीतिरस्ति, भेदोऽपि भासते अभेदोऽपि भासते, शुक्लः पटः इत्यपि प्रतीयते, शुक्लरूपवान् पटः, पटे शौक्ल्यम् इति यथा प्रतीयते, तद्वत् प्रकृतेऽपि स्यात्। प्रकृतेऽपि स्यात् इत्युक्ते अहं मनुष्यः इति अभेदप्रतीतिः स्यात्, देहेन्द्रियादिमानहम् इति वा, ममेदं देहादि इति वा भेदप्रतीतिः स्यात् इति न च शङ्कनीयम्। इष्टापत्तेः इति अनुक्त्वा तैः किमुक्तम् इति वा प्रत्ययः न च शङ्कनीयः। कुतः? इतरेतरम् अत्यन्त एकत्वम् आपाद्यैव अध्यासस्वीकारात्, भोः अत्यन्तम् ऐक्यम् एव तत्र अध्यस्यते, तादात्म्यं तत्र न अध्यस्यते, भेदग्रहो नास्ति इति वक्तुम् इच्छन्ति। भेदप्रतीति, पश्यन्तु अहं पुनः वदामि, भेदप्रतीतिरस्ति, तस्याः प्रतीतेः का गतिः, कथं सा भेदप्रतीतिः इति अग्रे ग्रन्थकारेण निरूप्यते। प्रकृते तु समाधानं किम् उच्यमानम् अस्ति इत्युक्ते भेदप्रतीतिः स्यादिति न शङ्का कर्तव्या, तत्र अत्यन्तम् ऐक्यमेव खलु अध्यस्यते। भेदं जानन्तु, तादात्म्यम् अध्यस्यते चेत् भेदोऽपि प्रतीयेत अभेदोऽपि प्रतीयेत, किन्तु अत्यन्तम् ऐक्यम् इत्युक्ते भेदप्रतीतिः नैव भवितुम् अर्हति इति आशयेन ग्रन्थकारेण उत्तरं दीयते। तदीय विवक्षा अग्रे स्पष्टी भविष्यति। इतरेतरम् इत्युक्ते परस्परम् अत्यन्त एकत्वमापाद्यैव अध्यासस्वीकारात् इति समाधानम् उक्तम्। एतदुपरि
झटिति अस्माकं सर्वेषाम् आशंका भवितुम् अर्हति। अत्यन्तम् एकत्वम् अध्यस्यते चेत् अयं तादात्म्याध्यासः इति किमर्थं व्यवह्रियते? एकत्वाध्यासः इति वक्तव्यं किल। भोः यदि तादात्म्यम् एकत्वम् अनयोः भेदः भवद्भिः न गृहीतः तर्हि मया किम् उच्यमानम् अस्ति इति न अवगन्तुं शक्यते। तादात्म्यं नाम भेदसहिष्णुरभेदः, ऐक्यमित्युक्ते अत्यन्ताभेदः इति वैलक्षण्यं ज्ञात्वा यः जानाति तस्यैव मदीयं वाक्यं श्रुत्वा अधुना तत्र ज्ञानम् उदेति। यदि अत्यन्तमैक्यमध्यस्यते इति उच्येत भवता तर्हि अयं तादात्म्याध्यासः इति कुतः व्यवहर्तव्यम्? अयम् एकत्वाध्यासः इत्येव व्यवह्रियताम्। इत्युक्ते तथा न, उभयथापि व्यवहारः अस्ति इति स्वयं ग्रन्थकारः समाधानं करोति। पश्यतु, तर्हि तादात्म्याध्यासः इति न वक्तव्यम्, किन्तु एकत्वाध्यासः इत्येव वाच्यम् इति चेत् न, पटस्य शौक्ल्यम् इतिवत् मम देहः इति भेदव्यवहारस्य दर्शनात्। भोः भेदव्यवहारोऽपि दृश्यते खलु, अभेदव्यवहारोऽपि अस्ति, भेदव्यवहारोऽपि अस्ति, अतः तादात्म्याध्यासः इति व्यवहर्तुं शक्यते। यद्यपि एकत्वमेव अध्यस्तं तथापि अयम् एकत्वाध्यासः न तादात्म्याध्यासः इति मया न उच्यते, भेदोऽपि तत्र व्यवह्रियमाणः दृश्यते। इदानीं भवतां मनसि किञ्चित् स्यात्, प्रागेव वक्तुं शक्यते स्म खलु इष्टापत्तिः, अनन्तरम् एतादृशं शङ्काविशेषं कृत्वा भोः भेदोऽपि व्यवह्रियते इत्युक्ते किमर्थं तथा उक्तम् इति वक्तुम् अग्रिमः ग्रन्थः अस्माभिः ज्ञातव्यः। अत्यन्तं सरलः विचारः अस्ति, मम देहः इति सर्वेषाम् अस्माकं प्रतीतिरस्ति, तावता देहात्मनोः भेदः अस्माभिः गृहीतः इति न अर्थः। मम इदं शरीरं देहा देहेन्द्रियादिमानहम् इति यद्यपि प्रतीतिरस्ति, यद्यपि वयं चिन्तयामः भेदावगाहिनी इयं बुद्धिः इति, किन्तु तथा नास्ति। भेदः न गृहीतः, भेदेन व्यवहारः अस्माभिः क्रियते, किन्तु भेदः अस्माभिः नैव गृहीतः वर्तते। अहं मनुष्यः इति ज्ञानस्य प्रतिबन्धकं ज्ञानं किं? मम शरीरम् इति ज्ञानं न। अहं मनुष्यः इति ज्ञानं न भवेत् चेत् अहं न मनुष्यः इत्येव तद्विरोधिज्ञानं भवेत्। पश्यन्तु, शुक्तिरजतयोः भेदं भवन्तः न जानन्ति वा? सर्वेपि जानन्ति शुक्तिः अन्या, रजतम् अन्यत्। तर्हि शुक्तिरजतयोः भेदं ज्ञात्वापि शुक्तिकायाम् इदं रजतम् इति भ्रमः कथं भवति? इत्युक्ते इदमेव कारणं तत्र, इदं रजतम् इति ज्ञानविरोधिज्ञानं कीदृशं भवेत्? शुक्तिका रजतं न इति ज्ञानं तद्विरोधि वा? तत्तु सर्वेषामस्ति, तथापि भ्रमो भवति खलु। अतः साक्षात् तद्विपरीताकारकं ज्ञानम् अपेक्षितम्। इदं रजतम् इति ज्ञानस्य बाधकं वा प्रतिबन्धकं वा ज्ञानं कीदृशम्? इदं रजतं न इत्येव ज्ञानम् अपेक्षितम्। शुक्तिका रजतं न इति ज्ञात्वा प्रयोजनं नास्ति। तद्वत् अहं मनुष्यः इति ज्ञानस्य बाधकं ज्ञानं कीदृशं स्यात्? नाहं मनुष्यः, तादृशं ज्ञानं कस्यचिदस्ति वा? मम देहः इति ज्ञानम् अस्तु नाम, मम देहः इति ज्ञानमस्तु, षष्ठी प्रयोगः कृतः, षष्ठी विभक्तेः प्रयोगः कृतः इत्येतावता मया भेदो गृहीतः इति न आयाति। घटस्य स्वरूपम् इति मया उच्यते, षष्ठी प्रयोगः कृतः, किं घटः अन्यः स्वरूपम् अन्यत्? आत्मनश्चैतन्यं, राहोः शिरः इत्यादि बहुलं प्रयोगाः दृश्यन्ते, यत्र भेदं विनापि षष्ठीप्रयोगः अस्ति। तर्हि मम देहः इति मया व्यवहृतम् इत्येतावता भेदः मया गृहीतः इति न आशयः इति वक्तुम् इच्छन्ति इमे ग्रन्थकाराः। अतः प्राक् इष्टापत्तिम् अनुक्त्वा इदानीं तैः श्रद्धया पदं प्रयुज्यते, भेदग्रहः अस्ति इति न वदन्ति, भेदेन व्यवहारमात्रमस्ति इति वदन्ति। पश्यन्तु पङ्क्तिम्, तर्हि तादात्म्याध्यासः इति न वक्तव्यं, किन्तु एकत्वाध्यासः इत्येव वाच्यम् इति चेत् न, पटस्य शौक्ल्यम् इतिवत् मम देहः इति भेदग्रहस्य दर्शनादिति न उक्तं, भेदव्यवहारस्य दर्शनात्। एतदुपरि शङ्का, सा समाना शङ्का भामत्यामपि अस्ति, भोः भेदग्रहः अस्ति चेत् अध्यासो न भवति खलु? किमर्थं? नियमः कः अस्ति? भामत्यां समीचीना पङ्क्तिरस्ति इति कृत्वा तदि तत्रत्यां पङ्क्तिं पठामि, अत्रापि सा एव पङ्क्तिरस्ति, अध्यासो हि भेदाग्रहेण व्याप्तः।
तद्विरुद्धश्च इह अस्ति भेदग्रहः सः भेदाग्रहं निवर्तयन् तद्व्याप्तम् अध्यासमपि निवर्तयति इति भामत्यां पंक्तिः समानः प्रश्नः अत्रापि अस्ति न च एवं सति भेदग्रहणे भेदाग्रहे व्यापके निवृत्ते तद्व्याप्यः अध्यासोपि निवर्तेत भोः अध्यासः भेदाग्रहेण व्याप्तः इति यत्र यत्र भेदाग्रहः तत्रैव अध्यासो भवितुम् अर्हति प्रकृते मम देहः इति व्यवहारः अस्ति तर्हि भेदो गृहीतः भेदः भेदग्रहः अस्ति चेत् अध्यासो न भवितुम् अर्हति इति आशयेन इयं पङ्क्तिः योजनीया न च वाच्यमिति अन्वयः एवं सति भेदग्रहणे भेदाग्रहे व्यापके निवृत्ते व्यापकं नास्ति चेत् व्याप्यमपि नास्ति इत्याशयः भेदाग्रहे व्यापके निवृत्ते इत्युक्ते व्यापकं नास्ति तद्व्याप्यः अध्यासोपि निवर्तेत इति न च वाच्यं भेदग्रहस्य अनङ्गीकारात् इदं पदं तैः ग्रन्थकारैः प्रयुक्तमस्ति अतः सम्यक् विवेचनं क्रियतां भेदव्यवहारः अस्ति भेदग्रहो नास्ति भेदः सम्यक् न गृहीतः अस्ति अस्माभिरपि बहु व्यवह्रियते वेदान्तः अस्माभिः पठितः देहेन्द्रियादिकम् आत्मा न इति ज्ञायते अस्माभिः तर्हि किं भेदः गृहीतः अस्माभिः न अस्माभिः एतावदेव ज्ञायते देहः आत्मा न इति उपनिषद् बोधयति तावदेव ज्ञायते अस्माकं साक्षिवेद्यः एतादृशः कोऽपि प्रत्ययो नास्ति पङ्क्तेः अर्थं जानीमः भोः वेदान्तेन इदं बोधितम् इति एतावदेव जानीमः अहं मनुष्यो न इति प्रतीतिरस्ति वा तथा प्रतीतिर्नास्ति अतः भेदेन व्यवहारः स्यान्नाम किन्तु भेदग्रहो नास्ति इति ग्रन्थकारः वक्तुमिच्छति पश्यतु न च एवं सति भेदग्रहणे भेदाग्रहे व्यापके निवृत्ते तद्व्याप्यः अध्यासोऽपि निवर्तेत इति वाच्यं भेदग्रहस्य अनङ्गीकारात् पश्यन्तु तस्यैव उपपादनं न हि लौकिकाः मद्देहः इति भेदं व्यवहरन्तोऽपि शास्त्रसंस्कारमन्तरेण देहाद्भिन्नमात्मानं गृह्णन्ति यावत्पर्यन्तं शास्त्रसंस्कारः सम्यक् दृढः न भवति तावत्पर्यन्तं भेदं व्यवहरन्ति किन्तु भेदं न गृह्णन्ति मद्देहः मम देहः इति भेदं व्यवहरन्ति किन्तु शास्त्रसंस्कारमन्तरेण देहाद्भिन्नम् आत्मानं न गृह्णन्ति तस्मात् अनुभवतः एकत्वाध्यासः एव व्यवहारतस्तु तादात्म्याध्यासः इत्यपि व्यपदेष्टुं शक्यते कुतः देहात्मनोः अहम् इति अभेदव्यवहारस्य मद्देहः इति भेदव्यवहारस्य च सद्भावात् भोः व्यवहारद्वयमपि अस्ति अहं मनुष्यः अहं स्थूलः अहं कृशः अहं गच्छामि इत्यपि व्यवहारः अस्ति मम देहः मम इन्द्रियम् इत्यादि व्यवहारोऽपि अस्ति अभेदव्यवहारोऽपि अस्ति भेदव्यवहारोऽपि अस्ति अतः अयं तादात्म्याध्यासः इति व्यवहर्तुं शक्यते वस्तुतस्तु एकत्वाध्यासः अनुभवानुसारेण एकत्वाध्यासः किमर्थमित्युक्ते भेदः न अनुभूतः भेदः व्यवह्रियते किन्तु अनुभूतं तु एकत्वमेव तदेव वदन्ति तस्मात् अनुभवतः एकत्वाध्यास एव व्यवहारतस्तु तादात्म्याध्यासः इत्यपि व्यपदेष्टुं शक्यते तत्र कारणं किम् देहात्मनोः अहम् इति अभेदव्यवहारस्य मद्देहः इति भेदव्यवहारस्य च सद्भावात् इतः परं क्षुद्रशङ्का काचित् भोः एकत्वाध्यासः इति वा उच्यतां तादात्म्याध्यासः इति वा उच्यतां को भेदः एकत्वम् ईस् ईक्वल् टु तादात्म्यं तयोः भेदः एव नास्ति तादात्म्यं नाम किम् एकत्वम् इति खलु अर्थः इत्युक्ते तथा न कश्चित् ईषत् शास्त्रीयः भेदः अस्ति सः अस्माभिः ज्ञातव्यः न च एकत्वमेव तादात्म्यम् इति वाच्यम् एकत्वम् एव तादात्म्यम् इति न च वाच्यं भेदः अस्ति अस्माभिः ज्ञायते सः भेदः भेदाभेदसहम् अन्योन्याभावविरोधि तादात्म्यं भेदविरोधि एकत्वम् इति तयोः विविक्तत्वात् अयं विवेकः कर्तव्यः भेदसहिष्णुरभेदः अत्यन्तभेदविरोधि तादात्म्यं वर्तते यत्किञ्चित् भेदविरोधि एकत्वं वर्तते तत्र तु एकत्वम् इत्युक्ते तत्र भेदांशः एव भेदांशः नैव प्रविष्टः वर्तते भेदविरोधि
एकत्वम् इति तयोः विविक्तत्वात्। इतः परम् अत्र यद्यपि पंक्तिद्वयम् अवशिष्टमस्ति अस्मिन् विचारे अध्यस्तमेव एकत्वम् इत्येतावत् पर्यन्तं तथापि तं भागं श्वः पश्यामः। श्वः इतोपि अध्यासस्य उपादानकारणं किम्? अज्ञानम् उपादानं भवति न वा? तत्र किञ्चित् बाधकम् अस्ति वा? किं प्रमाणम् अज्ञानस्य अध्यासं प्रति उपादानकारणत्वे किं प्रमाणम्? इत्येषः विचारः इतः परम् आरभ्यते। मिथ्याज्ञाननिमित्तः अध्यासः इति भगवत्पादैरुक्तं खलु तस्य भाष्यभागस्य वर्णनं। मिथ्याज्ञानं निमित्तकारणं वा उपादानकारणं वा, मिथ्या च तत् अज्ञानं वा मिथ्या च तत् ज्ञानं वा, भामतीकाराणां रीत्या अन्यथा अन्यादृशं व्याख्यानमस्ति, विवरणानुसारेण कीदृशं व्याख्यानम् इति इतः परम् अज्ञानवादः। बहुकालं यावत् अज्ञानस्य विचारः एव अस्ति। अज्ञाने प्रत्यक्षप्रमाणम्, अज्ञाने अनुमानप्रमाणम् इत्येतत् सर्वं प्रदर्श्यते, अज्ञानस्य भावरूपत्वं साध्यते। श्वः प्रथमतः अज्ञानम् अध्यासस्य उपादानकारणम् इत्येतत् अस्माभिः चिन्तनीयम् अस्ति। इत्येतावदेव उक्त्वा अद्य विरमामि। श्वः प्रायः अन्तिमं दिनं, यथाशक्ति कश्चित् घट्टभागः यथा समाप्येत तथा प्रयत्नं कुर्मः। अधुना समापयामि। यदि भवतां प्रश्नाः स्युः, विवक्षितांशाः स्युः, अभिप्रायविशेषाः स्युः तर्हि अवश्यम् अत्र प्रकटयन्तु इति निवेदनमस्ति। प्रश्नः नास्ति महोदय, अवगतमस्मि। आमां सम्यक् अस्ति। आमां सम्यक् अस्ति। सम्यक् अस्ति खलु? आं महोदय। अस्तु, तर्हि उपसंहरामः। आं महोदय, नमो नमः। स्वमात्रयानन्दयदत्र जन्तून् सर्वात्मभावेन तथा परत्र यच्छङ्करानन्दपदं हृदब्जे विभ्राजते तद्यतयो विशन्ति। श्वः मिलामः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।